गुरु साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। ओम श्री परमात्मने नमः। ओम श्री गुरुभ्यो नमः। अखंडमंडलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। सर्वप्रथमतः परम पूज्य योग ऋषि स्वामी महाराज एवं आयुर्वेद शिरोमणि आचार्य श्री महाराजयो सूक्ष्म उपस्थित्यां स्वानुभूतिकृतपूर्वकं नमन वंदनं करोमि। पतंजलि योग समिति नेपालस्य योग चौतारी कार्यक्रमस्य अध्यात्म संस्कार कार्यक्रमे अत्र विभिन्नानि विद्युतीय माध्यमेन उपस्थिताः सर्वेभ्यः जनेभ्यः नमस्करोमि, सुस्वागतं च करोमि। अद्य 80उत्तर-द्विसहस्रतमे वैक्रमाब्दे भाद्रमासस्य चतुर्दश दिवसे बृहस्पतिवासरे चान्द्रेण श्रावण शुक्ल पौर्णिमायां शुभतिथौ तथा च ईस्वीय सन् त्रयोविंशत्युत्तर-द्विसहस्रम् अगस्त 31 दिवसम् अद्यैव ऋषितर्पणी एवं रक्षाबंधन पर्वणि नेपाल देशे जनै पूर्णिमा इति नामेन प्रसिद्धम् अस्ति। एवञ्च अद्य अध्यात्म संस्कार कार्यक्रमस्य पञ्चचत्वारिंशोत्तर 800 श्रृंखला तथा श्रीमद् भगवद गीता स्वाध्यायन कार्यक्रमस्य 12उत्तर 100तम श्रृंखलायां सर्वप्रथमतः केदारेश्वर मंदिर पोखराया पीठाधीश परम पूज्य श्रद्धेय चिद्घन चैतन्य स्वामीजी महाराज महाभागाय चरणारविंदे प्रणमं वंदनम एवं दंडवतं करोमि तथा आसन ग्रहणार्थ विनम्र निवेदनं च करोमि। सुस्वागतं स्वामीजी महाराज। तथैव परम सद्देय पूजनीय वंदनीय आचार्य गुरुवर्य महाभागाय शत शत नमन पूर्वकं वंचासीनार्थ विनम्र निवेदनं करोमि। सुस्वागतं गुरुदेव। एवं प्रकारेण योग चौतारी कार्यक्रमस्य संयोजक महोदय एवं पयोसस्य केंद्रीय सदस्य आदरणीय लवराज भट्ट महाभागाय वंदन पूर्वकं सुस्वागतं करोमि। अध्यात्म संस्कार कार्यक्रमस्य संयोजक महोदय आदरणीय केशवराज मैनाली सहित योग चौतारी कार्यक्रम अंतर्गत संचालितानि विविधानि कार्यक्रमस्य संयोजका महानुभावान् सर्वे प्राविधिकाः मित्राणाम् एवं उपस्थिता अध्यात्मानुरागी दिव्यात्मानां सर्वेषां जनानां सादर प्रणाम कृतपूर्वकं सुस्वागतं करोमि। सुस्वागतं
सर्वेभ्यः सुस्वागतम्। अध्यात्म संस्कार कार्यक्रमस्य नियमित कार्यतालिकानुसारेण दीप प्रज्वलनकृत पूर्वकं कार्यक्रमस्य समुद्घाटन कर्तु हेतु अद्य संस्कृत दिवसस्य उपलक्ष्ये वयं सामूहिक रूपेण दीप प्रज्वलनं कुर्मः। सर्वेषां दीप प्रज्वलनार्थ विनम्र निवेदनं करोमि। शुभं करोति कल्याणमारोग्यं धनसम्पदां शत्रुबुद्धिविनाशाय दीपज्योतिर्नमोस्तुते दीपज्योतिर्नमोस्तुते। सर्वेषां जनानां धन्यवादाः सन्ति। अद्य षष्ठम संस्कृत दिवसस्य कार्यक्रमं अस्ति। संस्कृत भाषाया उत्थानयतु बहवः विद्वांसः अग्रजः प्रयत्नरताः सन्ति। वयम् अस्या भाषाया प्रचार एवं प्रवर्धनार्थ स्वस्वस्थानात् प्रयत्नं कुर्मः। संस्कृत दिवसस्य पुनीत अवसरे सर्वेषां शुभं कामये इति। कार्यक्रमस्य शेषभाग सञ्चालनार्थ अद्य आदरणीया रूबी पांडे महोदया समक्ष विनम्र निवेदनं करोमि, सुस्वागतं च करोमि। ओम नमो नमः। ओम नमो नमः। हार्दं धन्यवादः पूज्य अग्रजः श्रीकांत महोदयः। सर्वेभ्यो गुरुभ्यो नमो नमः। परम पूज्य स्वामी वर्यस्य एवं आचार्य जोशी गुरुवर्यस्य प्रति प्रणामांजलिं समर्पयामि। अत्र भक्तजनाः उत्साहपूर्वकम् उपस्थिताः सन्ति। भवतां सर्वेषां प्रति प्रणामः। अद्य षष्ठतमः संस्कृत दिवसः। नेपाल देशे प्रतिवर्षं श्रावणी पूर्णिमा अवसरे संस्कृत दिवसं निर्मन्ति। 5सप्ततिः उत्तर 2000तमे विक्रमाब्दे जरो किलो प्रतिष्ठानस्य आह्वानेन राज्यस्तरेषु संस्कृत दिवसं श्रावण पूर्णिमा दिने कुर्वन्ति। संस्कृत भाषाया महत्त्वं विज्ञाय जनाः समक्षं प्रेषितार्थं संस्कृत साहित्ये निहितं विशाल ज्ञानस्य अनुसन्धानार्थं वैदिक समुदाय येषां प्रति उत्प्रेरितार्थं एवं छात्रेभ्यः संस्कृतस्य अध्ययनाय प्रेरितार्थं च संस्कृत दिवसः मानयन्ति। संस्कृत विश्वस्य प्राचीनतमं भाषा अस्ति। संस्कृत भाषा राष्ट्रस्य एकतायाः आधारः अस्ति। संस्कृत भाषा नेपालस्य प्राणभूता भाषा च अस्ति। प्राचीन काले सर्वे जनाः संस्कृत भाषाम् एव वदन्ति स्म। संस्कृत भाषायाः महत्त्वं विज्ञाय सर्वे एषः भाषा पठनीया, सर्वत्र च प्रचार करणीया। जयतु संस्कृतम्। अधुना अहं स्वागत गीत गायनार्थम् आदरणीया अनीता महोदया समक्षं विनम्र निवेदनं करोमि। स्वागतम्। हार्दिक धन्यवादः आदरणीय। सर्वेभ्यो नमो नमः। ओम प्रणतिभावैर्व्याहरामः स्वागतं शुभवन्दनं। प्रणतिभावैर्व्याहरामः स्वागतं शुभवन्दनं। शब्दपुष्पैराचरामः शब्दपुष्पैराचरामः श्रीमतामभिनन्दनं।
शुभवन्दनं प्रणतिभावैर्व्याहरामः स्वागतं शुभवन्दनम् अतिथिदेवा वयं हृदयं सभाजनपात्रं विधाय अतिथिदेवा वयं हृदयं सभाजनपात्रं विधाय प्रीतिकुङ्कुमाक्षतैर्भावैः समं तस्मिन् निधाय प्रणतिभावैर्व्याहरामः स्वागतं शुभवन्दनम् नयनदीपै वयं कुर्मो नयनदीपैर्वयं कुर्मो मतिमतां नीराजनम् प्रणतिभावैर्व्याहरामः स्वागतं शुभवन्दनम् स्वागतं शुभवन्दनं स्वागतं शुभवन्दनम् ओम नमो नमः। धन्यवादः महोदयः, भवत्याः स्वरम् अति मधुरम् अस्ति। अद्य अहं संस्कृत दिवसस्य विषये प्रकाशनार्थं परम पूज्य आचार्य सुदर्शन गुरु महोदयः प्रति अनुरोधं करोमि। सुस्वागतं गुरुदेव। भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्जयत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिर्व्यसेमहि देवहितं यदायुः। ॐ स्वस्ति न इन्द्रो वृधस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरये। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। यं शैवासमुपासते शिव इति ब्रह्मेति वेदान्तिनो बौद्धा बुद्धयति प्रमाणपटवः कर्तेति नैयायिकाः अर्हं नित्यथ जैन शासनरताः कर्मेति मीमांसका सोऽयं वो विददातु वाञ्छितफलं त्रैलोक्यनाथो हरि त्रैलोक्यनाथो हरि। नमो नमः। ईश्वरस्य महती अनुकंपा अस्ति। वयं धन्यभागाश्च यत् वयं सर्वे अत्र पतंजलि अंतर्राष्ट्रीय योग चौतारी द्वारा आयोजितस्य अध्यात्म संस्कार कार्यक्रमे उपस्थिताः स्मः। अस्माकं सर्वेषां गुरुवर्याणां प्रति प्रणामाञ्जलिं समर्पयामि। कार्यक्रम संचालक महानुभाव दीप प्रज्वलन कर्तारः तथा
अद्य अस्मिन् कार्यक्रमे उपस्थितानां सर्वेषां महानुभावानां स्वागतं करोमि। अद्य एतस्मिन् कार्यक्रमे योग चौतारी कार्यक्रमस्य संयोजकाः, व्यवस्थापकाः, दैनिक कार्यक्रम संचालकाः अपि अनेका बहवः महानुभावाः उपस्थिताः सन्ति। तेषां सर्वेषां प्रतिनिधिरूपेण एतस्य कार्यक्रमस्य संयोजकानां यदि उपस्थिताः सन्ति तर्हि लवराज भट्ट महोदयानां स्वागतं करोमि सर्वेषां प्रतिनिधिरूपेण। तथैव अध्यात्म कार्यक्रमस्य व्यवस्थापकानां केशवराज मैनाली महाभागानामपि स्वागतं करोमि। पुनश्च अस्मिन् कार्यक्रमे अन्ये अपि आचार्याः गुरवः उपस्थिताः सन्ति। भवतां सर्वेषां स्वागतं करोमि। कार्यक्रम संचालन कर्ता कर्त्री संचालक संचालिका महोदयाः धन्यवादाः। देवभाषा संस्कृतं मातृभाषा संस्कृतं विश्वमूलं संस्कृतम् अहं पठामि संस्कृतम्। उपस्थित स्वाध्यायकर्तारः प्रिय मित्राणि, भवन्तः सर्वे जानन्ति यत् इदानीम् अस्मिन् समये 8वादनतः 9वादनपर्यन्तं दैनिकरूपेण अनवरतया गीतापाठ आवृत्तिपूर्वकं स्वाध्यायं कुर्मः। स्वाध्यायं प्रचलति वा? परन्तु दिनोऽयं विशेषः। अद्य संस्कृत संभाषण दिवसः। अद्य श्रावण शुक्ल पूर्णिमा अस्ति। अस्मिन्नेव दिने संस्कृत दिवसः अपि भवति। तेन संस्कृत दिवसः श्रावण पूर्णिमायाम् आयोज्यते। सर्वेषां प्रति अस्य संस्कृत दिवसस्य हार्दिकी शुभकामना। संस्कृत दिवसः संस्कृतस्य गौरवम् अस्ति, संस्कृताय समर्पितम् अपि अस्ति। अस्माकं देशे अयं षष्ठः संस्कृत दिवसः अस्ति। एवं मित्रदेशे भारतवर्षे संस्कृत दिवसः 54तमः दिवसः अस्ति। 54 54वाँ इति। अद्य अस्मिन्नेव दिने श्रावण पूर्णिमायां भ्रातृ भगिनी सौहार्द उत्सवः रक्षाबन्धनम् अपि अस्ति। सर्वेषां प्रति रक्षाबन्धनस्य हार्दिकी शुभकामना। अस्माकं देशे श्रावणी पूर्णिमा अवसरे संस्कृत दिवसं निर्मान्ति। श्रावणी पूर्णिमा अर्थात रक्षाबन्धनम्। अद्यैव ऋषीणां स्मरणं पूजनं समर्पण दिवसं च मानयन्ति। वैदिक साहित्ये श्रावणी इति वदन्ति स्म। एतस्मिन् दिने किं भवति? गुरुकुले वेदाध्ययनात् पूर्वं यज्ञोपवीत धारणं कारयन्ति। अयं संस्कारः उपनयन संस्कारः उपाकर्म संस्कारः वा उच्यते। एतस्मिन् दिने जनाः पुरातन यज्ञोपवीतं परिवर्तयन्ति, नूतनं यज्ञोपवीतं धारयन्ति। ब्राह्मणानां यजमानानां रक्षासूत्रं बध्नन्ति। ऋषयः एव संस्कृत साहित्यस्य आदिस्रोतारः। अतः श्रावणी पूर्णिमा ऋषि पर्वः। अतः संस्कृत दिवस रूपेण निर्मान्ति। एतस्य दिनस्य चयनं संस्कृत दिवस रूपेण कथं कृतवन्तः? प्राचीने समये अस्मिन् दिवसे एव
शिक्षणसत्रस्य आरम्भः भवति स्म। एतस्मिन् दिने वेदपाठस्य आरम्भः भवति स्म। तथैव छात्राः शास्त्रस्य अध्ययनं प्रारम्भं कुर्वन्ति स्म। वर्तमाने गुरुकुलेषु श्रावण पूर्णिमातः वेदाध्ययनस्य प्रारम्भः भवति। अतः एतत् दिनं संस्कृत दिवसरूपेण निर्मान्ति। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। संस्कृताय कृते जीवन संस्कृताय कृते यजन संस्कृताय शरीरं मे नैजं सर्वं ददाम्यहम्। जानाति विविधा भाषाः जानाति विविधा कला आत्मानं नैव जानाति यो न जानाति संस्कृतम्। संस्कृत शब्द संस्कृत सम्यक् परिष्कृतम्। संस्कृतस्य अर्थः सम्यक् परिष्कृतम् शुद्धम्। शुद्धम् अर्थात दोषरहितम्। दोषरहितम् कथम्? व्याकरणेन संस्कारितम् वा यत् तदैव संस्कृतम्। एवं च संस्कृत शब्दस्य उत्पत्ति कथम् या निष्पन्नः कथम्? सम उपसर्ग पूर्वकात् क्री धातु निष्पन्नः क्री धातोः निष्पन्नः अयं शब्दः संस्कृत भाषा इति नाम्ना संबोध्यते। संस्कृत एव देवभाषा, संस्कृत एव गीर्वाणवाणी, संस्कृत एव देववाणी, संस्कृत एव अमरवाणी, संस्कृत एव गीर्वाक् इत्यादि संस्कृतम् इत्यादिभिः नामभिः कथ्यते। इयमेव भाषा सर्वासां भाषाणां जननी अस्माकं संस्कृतेः प्राणस्वरूपा अस्माकं धर्मदर्शनादिकानां प्रसारिका सर्वासु अपि भाषासु प्राचीनतमा सर्वमान्या च मन्यते। अस्माकं समस्तमपि प्राचीनं साहित्यं संस्कृत भाषायाम् एव रचितमस्ति। समस्तम् अपि वैदिक साहित्य रामायणं महाभारतं पुराणानि दर्शन ग्रंथाः स्मृति ग्रंथाः काव्यानि नाटकानि गद्य नीति आख्यान ग्रंथाश्च अस्यामेव भाषायां लिखिताः प्राप्यन्ते। अनेक शास्त्राः ग्रंथाः संस्कृत भाषायां समुपलभ्यते। अनेन संस्कृत भाषायाः विपुलं गौरवं स्वयमेव सिद्ध्यति। पुनश्च अस्य संस्कृत दिवसस्य अवसरे हार्दिकी शुभकामना। अस्मिन् अवसरे गीतायाः पंचम अध्यायस्य त्रयोविंशत् श्लोकः अहम् उच्चारयामि। तस्य शांकर भाष्यम् अपि पठामि। नैव संस्कृत व्याख्या शांकर भाष्यम् अहं पठामि। अत्र शांकर भाष्यस्य वाचनं करिष्यामि। पंचम अध्यायस्य त्रयोविंशत् श्लोकः शक्नोति हैव यः सोढुं प्राक् शरीर विमोक्षणात्
काम क्रोधोद्भवं वेगं सयुक्तः स सुखी नरः शक्नोति इह एव यः सोढुं शक्नोति उत्साहते इह एव अस्मिन्नेव संसारे अस्मिन्नेव मृत्युलोके यावत् शरीरम् अस्ति तावत् यावत् जीवनमेव तावत् यः यः साधकः यः जनः यः मानवः यः मनुष्यः सोढुं प्रशयितुं कदा प्राक् पूर्वं शरीर विमोक्षणात् इति आमरणात् यः उत्साहते यः शक्नोति मरण सीमाकरणं जीवतः अवश्यं भावी ही काम क्रोधोद्भवो वेगः अनंत निमित्तवान् ही स इति यावत् मरणं तावत् न विस्रम्भणीयः इति काम किं काम इंद्रिय गोचर प्राप्ते इष्टे विषये श्रूयमाणे स्मर्यमाणे वा अनुभूते सुख हेतु या गर्धी तृष्णा इच्छा चाहना या गर्धी या तृष्णा स कामः क्रोधः किं क्रोधः च आत्मनः प्रतिकूलेषु अनुकूलेषु प्रतिकूलेषु आत्मनः प्रतिकूलेषु दुःख हेतुषु दृश्यमानेषु श्रूयमानेषु स्मर्यमानेषु वा यो द्वेषः दुःखानुशयी द्वेषः योग दर्शने अपि अस्ति दुःखानुशयी द्वेषः यो द्वेषः स एव क्रोधः अब कामोद्भवो वेगः किं तौ काम क्रोधौ उद्भवौ यस्य वेगस्य स काम क्रोधोद्भवो वेग रोमांचन हृष्ट नेत्र वदनाभि लिंगः अंतःकरण प्रक्षोभ रूपः कामोद्भवो वेगः एवं क्रोधोद्भवो वेगः गात्र प्रकंप प्रस्वेद संतष्टोस्त पुट रक्त नेत्रादि लिंगः क्रोध उद्भव वेगः तम काम क्रोधोद्भवं वेगं या उत्साहते प्रसहते जसले सहन गर्दछ इति सोढुं प्रसहितुं स युक्तः योगी इति सुखी च इह लोके स नरः स साधकः युक्तः योगी अस्ति सुखी अस्ति। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। हार्दिकी शुभकामना शुभ दिन धन्यवाद। हार्दं धन्यवादः। गुरुवर्य अद्य सरल रूपेण संस्कृत दिवसस्य विषये प्रकाशितवान्। अद्य सरल रूपेण संस्कृत भाषायां श्लोकस्य व्याख्यां च कृतवन्तः। अतः सर्वेभ्यः पक्षतः गुरुवर्यं प्रति प्रणामः वयम् अनुगृहीताः स्म। अद्य अहम् आदरणीया सरस्वती महोदया समक्षं प्रस्तुति हेतु अनुरोधं करोमि। नमो नमः। धन्यवादः अग्रजा। सम्मानीय सर्वेभ्यो गुरुभ्यो नमो नमः। वाञ्छा सज्जन संगतौ परगुणे प्रीतिर्गुरौ नम्रता विद्यायां व्यसनं स्वयोषितिरतिर् लोकापवादात् भयं भक्तिः शूलिनी शक्ति
मुक्तिरात्मदमने संसर्गमुक्तिः खले यस्ते निवसन्ति निर्मलगुणाः तेभ्यो महद्भ्यो नमः यस्ते निवसन्ति निर्मलगुणाः तेभ्यो महद्भ्यो नमः भोगे रोगभयं कुले च्युतिभयं वित्ते निर्पालाद् भयं मौने दैन्यभयं बले रिपुभयं काये कृतान्ताद् भयं सर्वं वस्तु भयान्वितं भुवि वैराग्यमेवाभयम् नमो नमः सर्वेभ्यो धन्यवादः महोदय। भवत्याः स्वरम् अपि च मधुरम् अस्ति। अद्य अहं गीतायाः श्लोकं वाचनार्थम् आदरणीया सुशीला महोदया प्रति अनुरोधं करोमि। धन्यवादः कार्यक्रम सञ्चालिका महोदया। श्री परमात्मने नमः। श्री गुरुभ्यो नमः। श्री सर्वेभ्यो नमो नमः। अद्य संस्कृतं दिवसम् अस्मिन् पुनितः अवसरे संस्कृतस्य संवर्धनस्य शुभं कामये। अहं संस्कृतं न जानामि, परन्तु सा संस्कृत भाषा मह्यम् अतीव रोचते। अत्र श्रीमद्भगवद् गीताया श्लोकं वाचनं करोमि। ते अर्जुनवाच कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा फलहेतुर्भुर्मा ते संगस्तकर्मणि धन्यवादः। योगस्थः कुरु कर्माणि संगं त्यक्त्वा धनञ्जय सिद्ध्यसिद्धयोः समो भूत्वा समत्वं योग उच्यते। ओम नमो नमः। नमो नमः। धन्यवादः। सम्यक् उच्चारणं भवति। अहं पुनः गीतायाः श्लोकं वाचनार्थम् आदरणीया देवी महोदया समक्षम् अनुरोधं करोमि। धेरै धेरै धन्यवाद आभार नमन छ आदरणीय रुही पाण्डेज्यू एवं आजका कार्यक्रम सञ्चालन सहजकर्ता श्रीकान्त काफ्लेज्यू। ओम नमो गुरुभ्यो गुरुपादुकाभ्यो नमः परेभ्यः परपादुकाभ्यः आचार्य सिद्धेश्वर पादुकाभ्यो नमो नमः श्री गुरुपादुकाभ्यः। मैले आदरणीय रुबीज्यूलाई के निवेदन गर्न चाहे भने मैले एउटा यो संगठन सूक्त वाचन गर्ने इच्छा राखेकी छु र यहाँ उपस्थित परम श्रद्धेय वन्दनीय गुरुज्यू जोशी गुरुज्यूमा सत कोटि कोटि साष्टाङ्ग प्रणाम सहित समा आदरणीय समुपस्थित सम्पूर्ण भगवत चरणानुरागी स्वाध्याय सत्संग प्रेमी महानुभावज्यूहरू एवं मित्रहरू विदुषीहरू ज्यूमा एक मुष्टमा ओमको अभिवादन टक्राउँदछु र
आज रक्षाबन्धन, जनै पूर्णिमा, ऋषि तर्पणी एवं संस्कृत दिवसको उपलक्ष्यमा सम्पूर्ण हजुरहरूलाई शुभकामना पनि व्यक्त गर्दछु। ओम वैदिक मङ्गलम। यो ओम सङ्गच्छध्वं सम्वदध्वं शम्भो मनांसि जानतां देवा भागं यथा पूर्वे संजानना उपासते समानि व आकुति समाना हृदयानि वः समानमस्तु ओ मनो यथा वः सुहासति। ओम शांति शांति शांति। धन्यवादः अग्रजः, उत्तमं प्रस्तुति भवति। अहम् एकं श्लोकं वाचनार्थम् आदरणीया उर्मिला महोदया प्रति अनुरोधं करोमि। धन्यवादः। ओम श्री परमात्मने नमः। ओम सर्वेभ्यो गुरुभ्यो नमः। वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि न्यन्यानि संयाति नवानि देहि। नमो नमः। धन्यवादः, भवत्याः उच्चारणं सम्यक् भवति। अद्य अहम् आदरणीय नारायण प्रसाद महोदय प्रति श्लोकस्य अनुरोधं करोमि। सर्वेभ्यो नमो नमः। म भर्तृहरिको एक दुई श्लोकहरू वाचन गर्न चाहन्छु। धैर्यं यस्य पिता क्षमा च जननी शान्तिश्चिरं गेहिनी सत्यं मित्रमिदं दया च भगिनी भ्राता मनः संयमः शय्या भूमितलं दिशोऽपि वसनं ज्ञानामृतं भोजनम् एते यस्य कुटुम्बिनो वद सखे कस्मात् भयं गोहिनः येयूराणि न भूषयन्ति पुरुषं हारान् चन्द्रोज्ज्वला न स्नानं न विलेपनं न कुसुमं नालङ्कृता मूर्धजा वाणेका समलङ्करोति पुरुषं या संस्कृता धार्यते क्षीयन्ते खलु भूषणानि सततं वाग्भूषणं भूषणम् विद्या नाम नरस्य रूपमधिकं प्रच्छन्नगुप्तं धनं विद्या भोगकरी यश सुखकरी विद्या गुरूणां गुरुः विद्या बन्धुजनो विदेशगमने विद्या परा देवता विद्या राजसु पूज्यते न तु धनं विद्या विहीनः पशुः। नमो नमः। धन्यवादः महोदय।
सम्यक् उच्चारणं भवति। अहम् आदरणीय तीर्थ महोदय प्रति वेद मंत्रस्य उच्चारणार्थम् आग्रहं करोमि। तीर्थ प्रसाद महोदय नास्ति, अनुपस्थितम् अस्ति। अग्रे गच्छतु। आदरणीय रामप्रसाद वस्ती प्रति श्लोक वाचनार्थम् अनुरोधं करोमि। धन्यवादः कार्यक्रम संचालिकाः जी। यो फोन आयो फेरि यसले डिस्टर्ब गर्यो। ठिक छ म गर्छु। ओम गुरुभ्यो नमः। ओम परमात्मने नमः। सर्वेभ्यो नमो नमः। अहम श्लोक वाचनं करोति। अन्तवन्त इमे देहा नित्ययुक्तः शरीरः अनासीनो अप्रमेयस्य तस्मादयुजस्य भारत। एनं वेत्ति हन्तारम् यश्चैनं मन्यते हतम् उभौ न विजानीतो नायं हन्ति न हन्यते। धन्यवादः। धन्यवादः। सम्यक् उच्चारणं भवति। अद्य अहम् आदरणीया प्रतिभा भट्टराई महोदया प्रति श्लोकस्य वाचनार्थं विनम्र अनुरोधं करोमि। ओम नमो नमः। अहम योग सूत्र योग वदतु। ओम अथ योगानुशासनं योगश्चित्तवृत्ति निरोधः तदा द्रष्टुः स्वरूपे वस्थानं वृत्तिसारूप्यमितरत्र वृत्तयः पञ्चतयः क्लिष्टाः प्रमाण विपर्यय विकल्प निद्रा स्मृतयः प्रत्यक्षानुमानागमाः प्रमाणानि पर्ययो मिथ्या ज्ञानं मतद्रूप प्रतिष्ठं शब्द ज्ञानानुपाति वस्तु शून्यो विकल्पः अभाव प्रत्यय लंबना वृत्तिर्निद्रा अनुभूत विषया संप्रमोषः स्मृतिः अभ्यास वैराग्याभ्यां तन्निरोधः तत्र स्थितौ यत्नोऽभ्यासः स तु दीर्घकाल नैरन्तर्य सत्कारा सेवितो दृढभूमिः दृष्टानुश्रविक विषय वितृष्णस्य वशीकार संज्ञा वैराग्यम् इति अहं वाचनं करोमि। धन्यवादः। धन्यवादः। सम्यक् प्रस्तुति। अद्य अहं पर्जना भट्टराई महोदया प्रति एकश्लोकस्य वाचनार्थम् अनुरोधं करोमि। ओम नमो नमः। गुरुचरण कमलेभ्यो नमः। सर्वेषां नमो नमः। धन्यवाद। नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिघ्रन् नश्यन् गच्छन् स्वपन् श्वसन् प्रलपन् विसृजन् गृह्णन् निमेषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन्। धन्यवादः। सम्यक् उच्चारणं भवति। अद्य अहं आदरणीय रामचंद्र गजुरेल महोदय प्रति श्लोकस्य वाचनार्थम् अनुरोधं करोमि।
ओम धन्यवाद। नमो नमः। आदरणीय संचालिका महोदयाः, आदरणीय गुरुदेव महाभागाः, सर्वेषाम् उपस्थितां जनाः सर्वेभ्यः प्रणाम करोमि। अहम् एक रचना लिखामि। एष विषय संस्कृत दिवसस्य अस्ति। अद्यः श्रावणी पूर्णिमा। एषः अवसरे संस्कृत दिवस निर्वान्ति। श्रावणी पूर्णिमा अर्थात रक्षाबंधनम, ऋषीणां स्मरणं, पूजनं, समर्पणं दिवसं च मानयन्ति। वैदिक साहित्ये श्रावणी इति वदन्ति स्म। एतस्मिन् दिने गुरुकुलेषु वेदाध्ययन पूर्व यज्ञोपवीत धारणं कारयन्ति। नेपाल देशे जरोकिलो प्रतिष्ठान संस्था अस्ति। एतत् संस्थास्य आह्वाने पंचसप्तति उत्तर 2000 विक्रमाब्दे श्रावण शुक्ल पूर्णिमा दिने संस्कृत दिवसस्य आरम्भं भवति स्म। संस्कृत भाषायां प्रारम्भं 5,000 वर्ष पूर्वे श्रावण शुक्ल पूर्णिमा दिने अभवत्। प्राचीन काले एतस्मिन् दिने वेद पाठस्य आरम्भ भवति स्म। अतएव एतत् दिने संस्कृत दिवसः रूपेण मानयन्ति। अधुनातन विश्वं वदावदः 97% भाषायां संस्कृतस्य प्रभावः अस्ति इति भाषाविदः वदन्ति स्म। नासा अनुसंधान केन्द्रानुसारेण विश्वस्य सर्वासु भाषासु स्पष्ट एवं कंप्यूटर विज्ञानस्य अनुकूलित भाषा संस्कृतः स्म इति प्रामाणिकः। अध्यात्मः, दर्शनः, ज्ञानः, विज्ञानः, इतिहासः, कलाः, संस्कृतिः, साहित्यः, योगशास्त्रः, आयुर्वेदः, भूगोलशास्त्रः, गणितः, ज्योतिषशास्त्रः सर्वेभ्यः संस्कृतः स्म। संस्कृत भाषायां महत्व विज्ञाय जनाः समक्षं प्रेषितार्थं संस्कृत साहित्ये निहितं विशाल ज्ञानस्य अनुसन्धानार्थं वैदिक समुदायः एषां प्रति उत्प्रेरितार्थम् एवं छात्रेभ्यः संस्कृतस्य अध्ययनार्थं प्रेरितार्थं च संस्कृत दिवस मानयन्ति। संस्कृत विषय प्राचीनतम भाषा, समृद्ध भाषापि च अस्ति। संस्कृत भाषायां संरक्षणार्थं एवं संवर्धनार्थं वयं संस्कृत पठनं प्रचारणं च अवश्यं करणीयम् अस्तु। ओम नमो नमः। अनम्यूटं करोतु दीदी। धन्यवादः रामचन्द्र गजुरेल महोदयः। सम्यक् लेखम् अस्ति। अद्य अहं गीतायाः श्लोकं वाचनार्थम् आदरणीय गुरु गुणराज महोदय प्रति अनुरोधं करोमि। गुणराज पोखरेल महोदय भवानी अष्टकं वाचयितुं वाचनं कर्तुम् इच्छति। ओम नमो नमः गुरुदेव। नमो नमः। अथ भवान्यास्तकं न तातो न माता न बन्धुर्न दाता न पुत्रो न पुत्री न भृत्यो न भर्ता न जाया न विद्या न वृत्तिर्ममैव गतिस्त्वं त्वमेका भवानी। भवाब्धावपारे महादुःखभीरु
पपात प्रकामी प्रलोभी प्रमत्तः कुसंसार पाश प्रबद्ध सदाहं गतिस्त्वं त्वमेका भवानी न जानामि दानं न च ध्यान योगं न जानामि तंत्रं न च स्तोत्र मंत्रं न जानामि पूजां न च न्यासयोगं गतिस्त्वं त्वमेका भवानी न जानामि पुण्यं न जानामि तीर्थं न जानामि मुक्तिं लयं वा कदाचित् न जानामि भक्तिं व्रतं वापि मातर् गतिस्त्वं त्वमेका भवानी कुकर्मी कुसंगी कुबुद्धि कुदासा कुलाचारहीन कदाचारलीन कुदृष्टि कुवाक्य प्रबंध सदाहं गतिस्त्वं त्वमेका भवानी प्रजेशं रमेशं महेशं सुरेशं दिनेशं निशीथेश्वरं वा कदाचित् न जानामि चान्यत् सदाहं शरण्ये गतिस्त्वं त्वमेका भवानी विवादे विषादे प्रमादे प्रयासे जले चानले पर्वते शत्रुमध्ये अरण्ये शरण्ये सदा मां प्रपाहि गतिस्त्वं त्वमेका भवानी अनाथो दरिद्रो जरारोगयुक्तो महाक्षीण दीनः सदा जाड्यवक्त्रः विपत्तौ प्रविष्ट प्रणष्ट सदाहं गतिस्त्वं त्वमेका भवानी गतिस्त्वं त्वमेका भवानी गतिस्त्वं त्वमेका भवानी इति श्रीमच्छंकराचार्य कृतं भवान्याष्टकं संपूर्णम्। ओम नमो नमः। नमो नमः। धन्यवादः महोदय। भवतः उपस्थितिम् एवं वाचनं प्रति प्रणामः। अत्र जूम माध्यमेन केन्द्रतः साधना केन्द्र पर्यन्तं कार्यरताः योगानुरागी जनाः भक्तजनाः अपि उत्साहपूर्वकम् उपस्थिताः सन्ति। भवतां सर्वेषां प्रति प्रणामः, धन्यवादाः च। अद्य विश्राम समय अभवत्, अतः शान्तिपाठं कृत्वा कार्यक्रमस्य विश्रामं कुर्मः। अद्य अहम् अध्यात्म संस्कार कार्यक्रमस्य संयोजक महोदय श्रद्धेय गुरु केशवराज मैनाली प्रति शान्तिपाठस्य हेतु विनम्र अनुरोधं करोमि। धन्यवादाः। नमो नमः। ओम श्री परमात्मने नमः। ओम श्री गुरुभ्यो नमः। केदारेश्वर शांति पाठं करोतु भवान् मैनाली महोदय। ओम सुन्नेको छ हजुर अहिले? शान्ति पाठमेव मात्रम्। हस्, अलिकति म यो गुरुदेवहरुलाई चाहिँ नमन गर्न चाहे गुरुदेव। हस्। ओम श्री परमात्मने नमः। ओम श्री गुरुभ्यो नमः। केदारेश्वर महादेव मणि सेवा आश्रमस्य पीठाधीशः परम पूज्य स्वामीजी महाराज गुरु नमो नमः। परम श्रद्धेय आचार्य जोशी महोदय धन्यवादः नमन वंदन करोमि। अहम भवतां सर्वेषां नमः धन्यवादः। अधुना वयं शान्ति पाठ करोमः। ओम देव शान्तिरन्तरिक्षे
शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुण शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि ॐ शान्तिः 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 अस्तु कार्यक्रमः विश्रामः समाप्तं भवति।